श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं अष्टादशः सर्गः भ्रातृभार्यापहरापराधकिनस्ते वधुरूपो दण्डो धर्म्य एवेति राम सामर्थयति। पूर्वं कृत निन्दातो अनुतप्तो वाली रामः क्षमयित्वा अङ्गद परिपालनं प्रार्थयते। तदङ्गीकृत्य रामो वालिनम् आश्वासयति। इत्युक्तप्रश्रितं वाक्यं धर्मार्थ सहितं हितं परुषं वालिना रामो निहतेन विच्छेतसा तं निष्प्रभमिवादित्यं मुक्ततोयमिवाम्बुदम्। उक्तवाक्यं हरिश्रेष्ठम् उपशान्तमिवानलम् धर्मार्थगुणसम्पन्नम् हरीश्वरमनुत्तमम्। अधिक्षिप्तस्तदा तदा रामः पश्चाद्वालिनमब्रवीत् धर्ममर्थं च कामं च समयं चापि लौकिकम्। अविज्ञाय कथं बाल्यान् मामिहाद्य निहर्हसे अपृष्ट्वा बुद्धिसम्पन्नान् वृद्धानाचार्य सम्मतान् सौम्यं वानरचापल्यात् त्वं मां वक्तुमिहेच्छसि। इक्ष्वाकूनामियं भूमिः सशैलवनकानना मृगपक्षिमनुष्याणां निहानुग्रहेष्वपि तां पालयति धर्मात्मा भरतः सत्यवान् ऋजुः। धर्मकामार्थतत्त्वज्ञो निग्रहानुग्रहे रतः नयश्च विनयश्चोभौ यस्मिन् सत्यं च सुस्थितं विक्रमश्च यथा दृष्टः स राजा देशकालमित् तस्य धर्मकृतादेशो वयमन्ये च पार्थिवाः च रामो वसुधां कृत्स्नां धर्मसन्तानमिच्छवः। यस्मिन् नृपतिशार्दूले भरते धर्मवत्सले पालयन् यकिलां पृथ्वीं कश्चरेद्धर्मविप्रियं ते वयं मार्गविभ्रष्टं स्वधर्मे परमे स्थिताः। भरताज्ञां पुरस्कृत्य चिन्तयामो यथा विधि त्वं तु संक्लिष्टधर्मश्च कर्मणा च विहार्हितः। काममन्त्रप्रधानश्च न स्थितो राजवर्त्मनि ज्येष्ठो भ्राता पिता वापि यश्च विद्यां प्रयच्छति त्रयस्ते पितरो ज्ञेया धर्मे च पतिवर्तिनः। यवीयानात्मनः पुत्रः शिष्यश्चापि गुणोदितः। पुत्रवत्ते त्रयश्चिन्त्या धर्मश्चैवात्र कारणम्। सूक्ष्म परम विज्ञेयः सतां धर्म प्लवङ्गम हृदिस्थ सर्वभूतानां ममात्या वेदशुभाशुभम्। चपलश्चपलैः सार्धं वानरैरकृतात्मनिभिः जात्यन्गैर् मन्त्रयन् प्रेक्षसे नु किम्। अहं तु व्यक्ततामस्य वचनस्य ब्रवीमि ते न हि मां केवलं रोषत्वं रोषात् त्वं विहार्हितुमर्हसि। तदेतत् कारणं पश्य यदर्थं त्वं मया हतः। भ्रातुर्वर्तसि भार्यायां त्यक्त्वा धर्मं सनातनम् अस्य तं धर्माणस्य सुग्रीवस्य महात्मनः। रुमायां वर्तसे कामात् स्नुषायां पापकर्म कृत् तद्व्यतीतस्य ते धर्मात् कामवृत्तस्य वानर भ्रातृभार्याभिमर्शोऽस्मिन्
दण्डोऽयं प्रतिपादितः न हि लोकविरुद्धस्य लोकवृत्तादपेयुषः दण्डा दन्यत्र पश्यामि निग्रहं हरियूतप न च ते मर्षते पापं क्षत्रियोऽहं कुलोद्गतः औरसीं भगिनीं वापि भार्यां वाप्यनुजस्य यः प्रचरेत नरः कामा तस्य दण्डो वदः स्मृतः भरतस्तु महीपालो वयं त्वादेव वर्तित त्वादेशवर्तिनः त्वं च धर्मादधिक्रान्तः कथं शक्यमुपोक्षितुम् उपेक्षितुं गुरुधर्म व्यतिक्रान्तं प्राज्ञो धर्मेण पालयन् भरतः काममुक्तानां विग्रहे पर्यवस्थितः वयं तु भरतादेशावधिं कृत्वा हरीश्वरं त्वद्विधान् भिन्नमर्यादान् निग्रहीतुं व्यवस्थिताः सुग्रीवेण च मे सख्यं लक्ष्मणेन यथा तथा दारराज्यनिमित्तं च श्रेयसकरः समे प्रतिज्ञा च मया दत्ता तदा वानरसन्निधौ प्रतिज्ञा च कथं शक्या मद्विदेनानवेक्षितुम् तदेभिः कारणैः सर्वैः महद्भिर्धर्मसंश्रितैः शासनं तव यद्युक्तं तद्भवान् अनुमन्यतां सर्वथा धर्म इत्येव द्रष्टव्यस्तव निग्रहः व्यस्तस्य स्योपकर्तव्यं धर्ममेवानुपश्यता शक्यं त्वयापि तत्कार्यं धर्ममेवानुवर्तता श्रूयते मनुना गीतौ श्लोकौ चारित्रवत्सलौ गृहीतौ धर्मकुशलैस्तथा तच्चरितं मया राजभिर्धृतदण्डाश्र कृत्वा पापानि मानवाः निर्मला स्वर्गमायान्ति सन्तः सुकृतिनो यथा शासनाद्वापि मोक्षाद्वा स्तेनः पापात् प्रमुच्यते राजा त्वशासन् पापस्य तदवाप्नोति किल्बिषम् आर्येण मम मान् छात्रा व्यसनं घोरमीप्सितं श्रमणेन कृते पापे यथा पापं कृतं त्वया अन्यैरपि कृतं पापम् प्रमत्तैर्वसु गातिपैः प्रायश्चित्तं च कुर्वन्ति तेन गच्छाम्यते रजः तदलं परितापेन धर्मतः परिकल्पितः वदो वानरशार्दूल न वयं स्ववशे स्थिताः शृणु चाप्यपरं भूयः कारणं हरिपुङ्गव तच्छ्रुत्वा हि महद्वीर न मन्युं कर्तुमर्हसि न मे तत्र मनस्तापो न मन्युर्हरिपुङ्गव वायुराभिश्च पाशैश्च कूटैश्च विविधैर्नराः प्रतिच्छन्नाश्च दृश्याश्च गृह्णन्ति सुबहून् मृगान् प्रदावितान् वा वित्रस्तान् विस्रन्दान् अतिविष्टितान् प्रमत्तान् अप्रमत्तान् वा नरा मांसाशिनो भृशं विद्यन्ति विमुखांश्चापि न च दोषोऽत्र विद्यते यान्ति राजर्षय यश्चात्र मृगायां धर्मकोविदाः तत्मा त्वं निहतो युद्धे मया बाणेन वानर अयुध्यन् प्रतियुध्यन्वा यस्माच्छाखा मृगो ह्यसि दुर्लभस्य च धर्मस्य जीवितस्य शुभस्य च राजानो वानरश्रेष्ठ प्रदातारेण संशयः तान्न हिंसयान्न शक्रोशोन्नाक्षिपेण प्रियं वदेत् देवा मानुषरूपेण चरन्त्येते महीतले त्वं तु धर्मम् अविज्ञाय केवलं रोषमस्थितः विदूषयसि मां धर्मे पितृपैतामहे स्थितम्
मुक्तस्तु रामेण वाली प्रव्यस्थितो प्रव्यतितो भृशं न दोषं राघवो राघवे दद्यो धर्मे दिगतनिश्चयः प्रत्युवाच ततो रामं प्राञ्जलिर्वानरेश्वरः यत्त्वमात्य नरश्रेष्ठ तत्तथैव न संशयः प्रतिवक्तुं प्रकृष्टे हि नाम कृष्टस्तु शक्नुयात् यदयुक्तं मया पूर्वं प्रमादात् वाक्यम् अप्रियं तत्रापि खलु मां दोषं कर्तुं नार्हसि राघव त्वं हि दृष्टार्थतत्त्वज्ञः प्रजानां च हिते रतः कार्यकारणसिद्धौ च प्रसन्ना बुद्धिरव्ययां मामप्यवगतं धर्मात् व्यतिक्रान्तमुपुरस्कृतं धर्मसंहितया वाचा धर्मज्ञ परिपालय बाष्पसंरुद्धकण्ठस्तु वाली सातरशनैः उवाच रामं सम्प्रेक्ष्य पङ्कलग्न इव द्विपः न चाप्मानमहं शोचे न तारां नापि बान्धवान् यथा पुत्रं गुणस्येष्ठ अमङ्गदं कनकाङ्गदं न समादर्शनदीनि न समाधन समादर्शनाद्दीनो बाल्यात् प्रभृति लालितः तटाक इव पीताम्बुर् उपशोषं गमिष्यति बालश्चाकृतबुद्धिश्च एकपुत्रश्च मे प्रियः नारियो राम भवता रक्षणीयो महाबलः सुग्रीवे चाङ्गदे चैव विदस्तव मतिसुत्तमाम् मतिमुत्तमां त्वं हि गोप्ता च शास्ता च कार्याकार्यविधौ स्थितः याते नरपते वृत्तिर्भरते लक्ष्मणे च या सुग्रीवे चाङ्गदे राजन्स्ता चिन्तयितुमर्हसि मद्योषकृतशोदोषां तां यथा तारां तपस्विनीं सुग्रीवो नावमन्येत तथावस्थातुमर्हसि त्वया ह्यनुगृहीतेन शक्यं राज्यमुपासितुं त्वद्वशे वर्तमानेन तव चित्तानुवर्तिना शक्यं दिवं राजयितुं वसुधां चापि शासितुं त्वत्तोऽहं वदमाकाङ्क्षन् वार्यमानोऽपि तारया सुग्रीवेण सह भ्रात्रा द्वन्द्वयुद्धमुपागतः इत्युक्त्वा वानरो रामं विरराम हरीश्वरः सतमाश्वासय रामो वालिनं व्यक्तदर्शनं साधुसम्मतया वाचा धर्मतत्त्वर्थयुक्तया न त सन्तापस्त्वया कार्य एतदर्थं प्लवङ्गमां न वयं भवता चिन्त्या नाप्यात्मा हरिसत्तम वयं भवद्विशेषेण धर्मतः कृतनिश्चयाः दण्डे यः पातये दण्डं दण्ड्यो पश्चापि दण्ड्यते कार्यकारणसिद्धार्था उभौ तौ नावसीदतः तद्भवान् दण्डसंयोगात् अस्माद् विगतकल्मषः गतस्वां प्रकृतिं धर्म्यां दण्डदिष्टेन वर्त्मनां त्यज शोकं च मोहं च भयं च हृदये स्थितं त्वया विधानं हर्यग्र्य न शक्यं मतिवर्तितुं यथा त्वत्यङ्गदो नित्यं वर्तते वानरेश्वर तथा वर्तेत सुग्रीवे मयि चापि न संशयः सतस्य वाक्यं मधुरं महात्मनः समाहितं धर्मपथानुवर्तितं निशम्य रामस्य रणावमर्दिनो वचः सुयुक्तं विजगादवानरः शराभितत्तेन विचेतसा मया प्रभाषितस्त्वं यद् जानता विभो इदं महेन्द्रोप
भीमा विक्रम प्रसादितत्वं क्षममे हरीश्वर। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे अष्टादशः सर्गः।